कीर्तिबलशो वीर्यादीनां विनाशनं भवेत् इति अतः महर्षेः खण्डोः उत्तमं वचनम् अहं यथार्थं करिष्यामि अन्तिमनिर्णयः उक्तः इदानीम् आनयैनं हरिश्रेष्ठ दत्तम् अस्य अभयं मया विभीषणो वा सुग्रीव यदि वा रावणः स्वयं स्यात् अहम् अभयं ददामि इति निर्णयं वदति सः अतः एव सकृदेव प्रपन्नाय तवास्मि इति च याचते इति गीताचार्येण अपि प्रतिपादितं वाक्यमिदं श्रूयतां सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः अत्र एतत् श्लोकद्वयमपि भगवता रामकृष्णावतारयोः दत्तानि प्रतिज्ञानि वचनानि अनन्तरं राघवेन अभयं दत्तं विभीषणः रामपादयोः पतित्वा भूमिं समवलोकयत् इति रामायणे वाक्यं सः वदति परित्यक्ता मया लङ्का मित्राणि च धनानि च भगवद्गतं हि मे राज्यं च गतं च सुखानि च इति श्रीरामः प्रतिज्ञां करोति दशग्रीवं सप्रहस्तं सहात्मजं हत्वा त्वां राजानं करिष्यामि सत्यमेतत् शृणु इति कम्बरामायणे बहु सम्यक् दत्तमस्ति यस्मिन् विषये अहम् एकमेव तमिळु भाषायां वचनं पठामि अत्र தாங்கள் திருமுடி சூட்ட அருளினீர் ஆயினும் அக்கள்வனான ராவணன் தம்பி என்ற உறவு கடன் ஒழியும் பொருட்டு தமது பாதுக்கைகளை அடியேனுக்கு முடியாக சூட்டி அருள் புரிய வேண்டும் என்று கேட்கிறான் விபீஷணன் அதனை கேட்டு ராமன் மனம் உருகி நெகிழ்ந்து ஹே விபீஷணா முதலில் நான் என் தம்பிகள் மூவரும் சேர்ந்து நால்வரானோம் குஹனோடு ஐவர் சுக்ரீவனோடு அறுவராயினோம் விபீஷணன் உன்னோடு சேர்ந்து எழுவரானோம் என்று கூறி பாதுகைகளை முடியாக சூட்டி தழுவிக்கொண்டான் விபீஷணனை இது तमिळु भाषायाम् अस्ति तस्य अर्थः भगवन् मम राज्याभिषेकं भवान् अनुगृहीतवान् तस्य चिन्ता नास्ति मम दुष्टरावणस्य अधर्मिणः दुराग्रजस्य सम्बन्धः यथा नश्यति तथा कर्तुं कृपया भवतः पादुकाः मम शिरसि निक्षिप्य अङ्गीकरोतु रामोऽपि उक्तवान् अनुकम्पेन प्रीत्या हे विभीषण त्रिभिः अनुजैः सह वयं चत्वारः आस्म अनन्तरं गुहेन सह पञ्च सुग्रीवेण सह वयं षट् इदानीं भवता सह वयं सप्त सहोदराः इति सः उक्त्वा तं परिष्वज्य अनुगृहीतवान् इति कम्बरामायणस्य वचनानाम् अनुवादः कृतः अत्र किञ्चिदेव समयं स्वीकरोमि अत्र श्रीरामस्य शरणागतिसिद्धान्तः प्रतिपादितः अस्य श्लोकस्य सामान्य अर्थः भवेत् अहं तवास्मि इति सकृदेव याचते प्रपन्नाय सर्वभूतेभ्यः अभयं ददामि एतत् मम व्रतम् इति सः वदति अत्र गूढार्थाः केचन भवन्ति एव सकृत् एकवारं शरणागतिः कृता चेदपि पर्याप्तं फलति इति अर्थः अभयम् इति पदस्य अर्थः अत्र एवं व्याख्यानं कृतं पूर्वाचार्यैः सः अभयं गतो भवति इति उपनिषद्वाक्यस्य स्मारकरूपेण अभयम् इति पदं मोक्षं सूचयति इति एकं व्याख्यानं सर्वभूतेभ्यः इति एकं पदं तत्र सर्वभूतेभ्यः अत्र शत्रवः मित्रवेषधारिणः शरीरेन्द्रियाणि तेषां सदृशाः अदृश्याः इत्यादिभ्यः सर्वेभ्यः भयकृद्भ्यः भगवान् त्रायते इति अर्थः भवति सर्वभूतेभ्यः व्रतम् इति पदम् अभयप्रदानकार्यं भगवता दृढव्रत अनुष्ठानरीत्या नियमेन क्रियते इति व्रतम् इति पदं पुनः सर्वभूतेभ्यः इति पदं चतुर्थी विभक्तौ अपि अस्ति पञ्चमी विभक्तौ अपि अस्ति तत्र
अभयम् इति पदेन अन्वितश्चेत् पंचमी भक्तिः तत्र भयकृद्भ्यः सर्वभूतेभ्यः परित्राणम् इति अर्थः भवति। यदि ददामि इति पदेन अन्वितं भवति तदा चतुर्थी विभक्तिः समस्तचेतनेभ्यः अपि तारतं विना अभयं ददामि इति अर्थः। पुनः संशयः, याचते प्रपन्नाय इति एकवचने अस्ति, पुनः कथं सर्वभूतेभ्यः इति बहुवचने परस्पर अन्वयः कथम् इति प्रश्नः उद्भवेत्। तथा तस्यापि परिहारः सूच्यते। कश्चन एकः एव शरणागतिं करोति चेदपि तस्य कारणात् भगवान् तस्य सहचराणामपि मोक्षं ददाति, अभयं ददाति इति अर्थः कृतः। अत्र विभीषणः एव एकः एव शरणागतिं कृतवान्, परन्तु तस्य सहचराः 4 आसन्, तेषामपि अभयं दत्तम् इति अर्थः कृतः। अत्र श्रीवैष्णवसिद्धान्तस्य कश्चन महार्थः दर्शितव्यः अस्ति। पूर्वाचार्यैः उपदेशः कृतः। इदानीन्तनकाले कलियुगे सर्वैः पामरैः ज्ञानयोग भक्तियोग कर्मयोगादि उपायैः मोक्षसाधनकार्यं बहु कष्टकरम् अशक्यम् इति अभिप्रायः। अतः एव शरणागतिः इति बहु सुलभोपायः दर्शितः। प्रपत्तिः इत्यपि एकः अर्थः तस्य अपरं पदं। तत् प्रपत्तिः धर्मः अवलम्ब्यताम् इति सिद्धान्तः। अत्रापि सम्पूर्णशरणागतिः इति भवितुं 5 अंशाः सन्ति। आकिञ्चन्यम्, अनन्यगतित्वं, प्रभुः रक्षति इति महादृढविश्वासः, पारतन्त्र्यं, कैङ्कर्यम् इति 5 अंशाः। अत्र आकिञ्चन्यम् इत्युक्ते यः शरणागतिं करोति सः प्रपन्नः अकिञ्चनः भवेत्, किञ्चिदपि तस्य समीपे नास्ति, निस्सहायकः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति श्रीकृष्णः उक्तवान् खलु, गीताचार्येण उक्तं। यदुक्तं तत् सत्यं युक्तमपि। तत् सूचयति प्रपन्नः अन्यान् सर्वान् उपायान् त्यक्त्वा अकिञ्चनः भवेत्। अतः एव विभीषणः वदति खलु, परित्यक्ता मया लङ्का, सुखानि धनानि सर्वाणि। सः अकिञ्चनः इदानीम्। अतः एतत् लक्षणम्। अन्यत् अनन्यगतित्वम्, आत्मोद्धारार्थम् अन्या कापि गतिः नास्ति इति मनसा पूर्णतया चिन्तयेत्, सः विश्वसेत्, तथा एव तदेव अनन्यगतित्वं। विभीषणः लङ्कां परित्यज्य रावणं मूलाधारं तम् अपि परित्यज्य निर्गतिको भूत्वा रामस्य शरणम् आगतवान्, तदेव अनन्यगतित्वं। पुनः रक्षति इति दृढविश्वासः, प्रभुः निश्चयेन मां रक्षति इति पूर्णविश्वासेन श्रद्धया सः आगतवान् अत्र। अतः तृतीयं लक्षणं, शरणागतस्य लक्षणं, रामः निश्चयेन रक्षति इति दृढविश्वासः। पारतन्त्र्यं, तत्र स्वातन्त्र्यं किञ्चिदपि नास्ति। भगवदाज्ञाम् अनुसृत्य तदेव अनुसृत्य अहं कार्यं करोमि इति दृढसङ्कल्पः, तदेव पारतन्त्र्यं। तस्य दासः भूत्वा अहं जीवनं यापयामि इति। अतः एव पूर्णतया सहायं कृतवान्, सर्वेषु विषयेषु रामस्य सहायं कृतवान् सः। क्षम्यतां, तद् पञ्चमं लक्षणमस्ति कैङ्कर्यं। कैङ्कर्यम् इत्युक्ते किमपि करोति इति दासस्य किङ्करः इति नाम। किङ्करस्य भावः कैङ्कर्यम्। अत्र विभीषणः रामार्थं किमपि करोति, तस्य दासः अभवत् इदानीं, तदेव कैङ्कर्यम् इति पञ्चमं लक्षणम्। एतानि सर्वाणि शरणागतिधर्मस्य बहुमुख्यलक्षणानि इति श्रीवैष्णवमते रामानुजमते सिद्धान्तः तथा अस्ति। अतः येषु 5 अंशेषु अपि किञ्चित् महाविश्वासस्य किञ्चित् न्यूनता भवति चेदपि प्रपत्तेः साफल्यं न भवति इत्यपि उच्यते। अतः एव भगवद्रामानुजाचार्यः चिन्तितवान्,
कलियुगे मानवानां तावान् दृढविश्वासः श्रद्धादिविषयाः भगवतः विषये भवति वा इति सन्देहः कलियुगे भवति वा इति सन्देहः अभवत्। अतः तेन चिन्तितं कोऽपि परिहारः एतदर्थं निवारणोपायः निश्चयेन भवेदिति चिन्तितं। सः दृढविश्वासेन श्रद्धया च श्रीरङ्गनाथम् अनवरतं प्रार्थितवान्। श्रीरङ्गनाथोऽपि रामानुजस्य प्रार्थनाम् अङ्गीकृत्य तस्य शिष्यकोटिभ्यः आत्मसम्बन्धिभ्यः सकलजनतार्थं मोक्षसाम्राज्यं प्रदत्तवान् इति उच्यते। एकवारं केवलं श्रीरामानुजाचार्यः शरणागतिं कृतवान्, परन्तु तस्य शिष्यकोटिभ्यः समस्तजनेभ्यः अभयं दत्तं, शरणागतिः दत्ता इति विषयः उच्यते। अतः एतद् रहस्यमिदं श्रीरामानुजाचार्येण रचिते गद्यत्रयम् इति एकं तत्र शरणागतिगद्यं, श्रीरङ्गगद्यं, वैकुण्ठगद्यम् इति गद्यत्रयम् इति विषयः। अत्र शरणागतिगद्ये सूचितम् एतद् विषयः सूचितः इति पूर्वजाः वदन्ति। रामानुजस्य प्रार्थनाम् अङ्गीकृत्य श्रीमहालक्ष्मीः अभयं दत्तवती। अस्तु ते सर्वं तयैव सम्पत्स्यते इति उक्तं। तस्य अर्थः भवति सर्वेषां कृते अभयप्रदानं कृतम् इति। श्रीभगवतापि एषः विषयः प्रतिज्ञावचनरूपेण दृढीकृतः। मा भूदत्र संशयः, अनृतं नोक्तपूर्वं मे कदाचन, न वक्ष्ये कदाचन, रामो द्विर्नाभिभाषते, सकृदेव प्रपन्नाय तवास्मि इति याचते, अभयं सर्वभूतेभ्यो ददाम्येतद् व्रतं मम इति सः उक्तवान् खलु। रामावतारे कृष्णावतारे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति। एतत् सर्वं मयैव उक्तम् इति उक्त्वा श्रीरङ्गनाथः कलियुगे श्रीरामानुजाचार्यं प्रति उक्त्वा एतत् सर्वं दृढीकृतवान् इति उच्यते। एवं सम्बन्धिजनतायाः शिष्यकोटिभ्यः मानवकुलस्य उद्धारार्थम् आचार्यवर्येण श्रीरामानुजाचार्येण कृतस्य शरणागतिकार्यस्य सम्बन्धिनिस्तारणम् इति अर्थः इति श्रुतिप्रकाशिकाचार्येण समर्थितमस्ति। एषः एव विषयः पुनः वेदान्तदेशिकाचार्येण अपि, तस्य वेङ्कटाध्वरिः इति वेदान्तदेशिकः, तस्य न्यासतिलकम् इत्यस्मिन् ग्रन्थेपि दृढीकृतः अस्ति। सः उक्त्वा धनञ्जयविभीषणलक्ष्ययाते प्रत्याय लक्ष्मणमुनेर्भवता वितीर्णं श्रुत्वा वरं तदनुबन्धमदावलिप्ते नित्यं प्रसीद भगवन् मयि रङ्गनाथ इति सः उक्तवान् अस्ति वेदान्ताचार्यः। एवम् एतावान् अर्थः सकृदेव प्रपन्नाय तवास्मीति च याचते, अभयं सर्वभूतेभ्यो ददाम्येतद् व्रतं मम इति श्लोके श्रीरामेण अन्तिमनिर्णयः दत्तः। तथैव भगवतः कृष्णस्य अपि सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इति अस्ति खलु। एतद् श्लोकद्वयं प्रतिदिनं प्रत्येकेन श्रीवैष्णवेन स्मर्येते। एतत् श्लोकद्वयं स्मर्यते इति अस्माकं सिद्धान्तं। शरणागतिविषये भगवतः उपदेशः इति उच्यते। सर्वेभ्यो नमः। महान् दोषः विषये यद् प्रस्तुति पश्चात् प्रश्नाः न स्वीकृताः। प्रश्नः इति न, केवलं विचारार्थं केवलं वदामि। तत्र शरणागतिसमयान् पञ्च भवती उक्तवती, तद् विहाय अन्यत् किञ्चित् इदानीं वृद्धाभवं श्रवणे किञ्चित् शरणागतिसमयान् पञ्च भवती उक्तवती,
कण्डीषन्स् शरणागतिनिमित्तम् एते समयाः इति पञ्च उक्तवती। तद्विहाय अन्यत् यद्यदुक्तं शरणागतिसिद्धान्तापेक्षया, यतः शरणागतित्वं भक्तनिष्ठं, शरणागतरक्षणं शरणागतवात्सल्यं भगवन्निष्ठं। यद्यत् भवत्या वर्णितं तत्सर्वं शरणागतवत्सलत्वस्य शरणागतरक्षणस्य तान् पञ्च समयान् विहाय अन्यत् सर्वम्, अतः शरणागतिसिद्धान्तः वा अथवा शरणागतवत्सलसिद्धान्तः वा इति पुनः इदानीं शरणागतित्वं भक्तनिष्ठं, शरणागतवत्सलत्वं भगवन्निष्ठं। भवत्या यः विषयः उपपादितः सः शरणागतवत्सल भावसम्बद्धः विषयः, भगवतः आदेशः। भगवान् उक्तवान् शरणागतं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, एतत् सर्वं भगवतः वाक्यम्। अतः शरणागति सिद्धान्तः न, यथा इदानीं बौद्धधर्मे बुद्धं शरणं गच्छामि, धर्मं शरणं गच्छामि, संघं शरणं गच्छामि, तत्र उत्तमपुरुषप्रयोगात् तत्र या शरणगमनमस्ति तत् व्यक्तिनिष्ठमस्ति, भगवन्निष्ठं न। अत्र भवत्या यत् वर्णितमस्ति तत्सर्वं भगवन्निष्ठं। यत्र धर्मः इति वयं स्वीकुर्मश्चेत् तत्र शरणागतिधर्मस्य शरणागतिधर्मस्य अथवा शरणागतरक्षणधर्मः, शरणागतिधर्मः भक्तनिष्ठः, शरणागतरक्षणधर्मः भगवन्निष्ठः। अतः शरणागतिधर्मः न, शरणागतरक्षणधर्मः। केवलं विचारार्थम् अहं वदामि, केवलं एतदर्थं न, खण्डनं न, केवलं स्पष्टीकरणार्थम्। इदानीम् अहं कुत्र कुतूहली अस्मि इति, भगवान् शरणागतस्य रक्षणं करोति, सः उक्तवान् अहं विश्वसिमि इति एकेन कारणेन मया भगवतः शरणागमनं करणीयं वा, अथवा शरणागति भवेत्, मम शरणागतिः भवेत् इत्येतदर्थम् अन्य विचाराः यदि तत्र तत्र लभ्यन्ते ते विचाराः मां शरणागतित्वाय प्रेरयेयुः। शरणागतिसिद्धान्तं यदि प्रतिपादयति तर्हि शरणागतिः किमर्थं करणीया इत्यस्य सम्बन्धे विचाराः अधिकाः अपेक्षिताः। इत्र विभीषणेन यद् उक्तं यत् कृतं तत् शरणागतस्य धर्मः। यत्र कृष्णे भगवता यत् कृतं तत् शरणागतिधर्मस्य लक्षणं, तत्र तेन तदुक्तं तत् तस्य धर्मस्य लक्षणम्। अतः द्वयमपि यत्र समर्थितम्। शरणागतधर्मः योग्यः अस्ति, विभीषणेन तत् नाम अनन्यगतिकत्वम् एतत् सर्वं परित्यज्य आगतवान् इत्यादि इत्यादि सम्यक् अस्ति। मम तेन सह एतदपि संयुक्तं चेत्, इदानीं भवत्या उक्तेन सह मया शरणागतिः किमर्थं करणीया इति विषये तत्र तत्र शास्त्रेषु किञ्चित् इतोपि अधिकं लभ्यते। इदानीम् अन्यमार्गान् परित्यज्य, इदानीं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति उक्तवान्। किमर्थम् अन्यमार्गान् परित्यज्य शरणागति एव करणीया? अहम् अन्यमार्गेषु अपि गच्छामि, तदा शरणागतिधर्मस्य वैशिष्ट्यं नाम किमर्थं शरणागतिः कर्तव्या इत्यस्य किञ्चित् वैष्णवधर्मे एव भवत्या उक्तं वैष्णवधर्मे अस्य समीचीनं भवति। सत्यं। सर्वधर्मान् परित्यज्य, न तु सर्वेषु अपि दर्शनेषु अयं विचारः नास्ति इति मम
तदङ्गीकरोमि भवेत् आपणः मध्ये स्पष्टीकरणं भवितव्यं निश्चितं किञ्चित् चिन्तनीयं चिन्तनीयं भवति चिन्तयित्वा मया वक्तव्यमस्ति निश्चितं सर्वपापेभ्यो मोक्षे इच्छामि तत्र शरणागतिः नास्ति शरणागतिः तथा नास्ति तत्र धर्मः शरणागतिधर्मः इत्यत्र द्वयस्य कर्म संयुक्तमस्ति खलु शरणागतस्य अनन्तरं यः शरणागतिं ददाति तस्य अपि अतः धर्मद्वयमपि अत्र अनुष्ठितम् इति यः विभीषणस्य धर्मः आसीत् तेन अनुष्ठितं शरणागतिं यः ददाति तस्य धर्मः यः आसीत् तत् तेन अनुष्ठितः किन्तु विस्तारेण वक्तव्यं भवति अन्यः प्रश्नः मनसि प्रश्नः समुद्भवति प्रश्नः समुद्भवति तत् न जाने प्रासङ्गिकमस्ति न वा किन्तु गद्यत्रये एकस्मिन् स्थाने रामानुजेन उक्तमस्ति तवानुभूतिसम्भूत प्रीतिकारितदास्तां मया अधिकविवरणं दातव्यं भवति चिन्तयित्वा एतत्तु कथयति तव इति ईश्वरस्य तवानुभूति अनुभवः तवानुभूतिसम्भूत सञ्जात प्रीति कारितदासतां किञ्चित् अधिकविवरणं दातव्यं भवति अहं चिन्तयित्वा न तर्हि मनसि किमस्ति यद् एते जनाः तु प्राचीनकाले अभवन् विभीषणः रामः तर्हि ये तान् जनान् साक्षात् न जानन्ति ये न जानन्ति तैः कथम् अनुभूति प्राप्तव्या भक्तिमार्गेण तस्तु तवानुभूतिः यदस्ति यदि कलियुगे सर्वैः ज्ञानमार्गः अनुष्ठितुं तत्र तैः सर्वैः न शक्यते इत्येव भक्तिमार्गः तदपि कष्टाय क्लेशाय इति यदा अभवत् कलियुगे भक्तिमार्गः अपि दृढभक्तिः दृढविश्वासः न अशक्यम् इति कारणात् एव एकवारं शरणागतिं करोति चेत् पर्याप्तम् अहं तत् स्मरामि इति मया किं विवक्षितं यत् भक्तिः बाष्पन्तः आगता भक्ति बाष्पन्तः आगता तर्हि तवानुभूतिः स्पष्टमस्ति तवानुभूतिः भक्तीनाम् अनुभवः अनुभूतिः स्पष्टमस्ति किन्तु ईश्वरविषये तादृशानां जनानां विषये तादृशी अनुभूतिः भक्त्या शक्यते इति चिन्तयामि भवदनुभूतिरस्ति साक्षादस्ति सा तवानुभूतिः बौद्ध धर्मे विद्यमानं बुद्धं शरणं गच्छामि तदपि एक समानं किल शरणागतत्वं तत्र विद्यमानम् अत्र विद्यमानं संघं शरणं गच्छामि बुद्धं शरणं गच्छामि तदपि समानं न तत्र किमस्ति तत्र ईश्वरविषये यद् विभूतयः सन्ति ते बौद्धाः न स्वीकुर्वन्ति तत्र केवलं धर्मं सङ्गं शरणं सत्यं न परन्तु दैवीकं नास्ति तत्र धर्मं पश्चात् सङ्गं किन्तु बुद्धस्य स्वरूपं भिन्नमस्ति यथा
गुरुशरणं कोऽपि गच्छति तर्हि ईश्वरशरणं गुरुशरणात् भिन्नं भवति एवं भविष्यति क्षम्यतां तर्हि सिक्खधर्मे गुरुः एव तत्र ईश्वरः तत्र गुरुशरणं तदीश्वरशरणम् एव परन्तु केवलं सन्दर्भवशात् वदामि भवत्याः सम्बन्धं न गुरुशरणम् इति उक्तम् इति कारणतः इदानीम् इङ्ग्लिश् भाषायाम् एकः शब्दः एव आगतः किल गुरुडम् बहवः गुरवः अद्य इदानीं मोक्षार्थम् एजेण्ट्स् अभवन् मां विना भवतः मोक्षः नास्ति इति तत् तन्नाम्ना अद्य इति साधुसम्पन्नं तर्हि साम्प्रतं हेममूर्तिमाभागः विद्यते प्रतिवर्षम् आगच्छति वयमुक्तितः तत्र भक्तिदां विषयः मतं तत्र मतमिति मन्ये धर्मात् विद्यते स्पष्टीकरिष्यति सर्वेभ्यः नमस्कारः। अस्मिन् मेलने भागं स्वीकर्तुं धन्यवादः वदामि। उच्चैः अस्ति प्रायशः। अस्तु अहम् उच्चैः वदामि। अस्तु अस्मिन् मेलने वक्तॄणां के सन्ति तस्य स्तरः किञ्चित् अग्रे अस्ति। मम सरलसंस्कृतेन अहं किञ्चित् वदामि 5 निमेषाः पर्यन्तम् एव। मम भाषणस्य नाम मतम् उत गतानुगतिकत्वम् इति। गतानुगतिकत्वम् इति पदस्य एकां कथा अस्ति। एकस्मिन् श्लोके वदति गतानुगतिको लोकः न कोऽपि पारमार्थिकः गङ्गासैकतलिङ्गेषु नष्टं मे ताम्रभाजनम् इति श्लोकः अस्ति। एषः श्लोकः एकस्यां कथायाम् अस्ति। एकः भिक्षुकः गङ्गास्नानार्थं कर्तुं गच्छति, परन्तु तस्य हस्ते एकं धनपूर्णं ताम्रपात्रम् अस्ति। सुरक्षिते प्रदेशे स्थापनीयं। सिकितासु ताम्रपात्रं स्थापयति। ताम्रपात्रं कुत्र स्थापितवान् इति ज्ञातुं तस्य एकं शिवलिङ्गं कृत्वा तस्य उपरि तत्र स्थापयित्वा सिकितासु तस्य उपरि एकं शिवलिङ्गं कृत्वा तस्य पूजाम् अपि कृत्वा तस्य उपरि एकं पुष्पं स्थापयित्वा स्नानार्थं गच्छति। परन्तु अनन्तरं जनाः तत्र आगत्य तत् दृष्ट्वा अत्र सम्प्रदायः इति चिन्तयित्वा ते अपि एकैकः शिवलिङ्गं निर्माणं कृत्वा तस्य उपरि पुष्पं स्थापयन्तवन्तः। अतः अस्माकं भिक्षुकः गङ्गास्नानं कृत्वा एषः श्लोकः उक्तवान्, यतः तस्य कुत्र स्थापितवान् इति न ज्ञातम्। अतः गतानुगतिकत्वम् इति ततः प्राप्तः। मतस्य सम्बन्धः अपि अस्ति तस्मिन् इति अहं विवरणं करोमि। गतानुगतिकत्वम् इति साधु वा न वा इति प्रश्नः अपि मतस्य सम्बन्धः अपि अस्ति। You can get the first slide now, first picture, and then we'll go from there. So गतानुगतिकत्वं कुतः इति अधिकाः जनाः तस्य स्वेच्छया गच्छन्ति वा अथवा इति फैड् इति गतानुगतिकत्वम् अथवा स्वस्य मतम् अस्ति वा किमपि गानं श्रोतुम् अपि गन्तुम् इच्छन्ति वा अथवा अन्ये अपि गच्छन्ति इति चिन्तयित्वा तत्र गत्वा मम सङ्गे मम स्तरः उपरि अस्ति अतः गतानुगत्वं प्राप्तम्। Next. अतः तत्र जनाः कमपि श्रोतुं गच्छन्ति तथा एव। नेक्स्ट्। तथा एव अपि अस्ति। ते केवलं
इति जन्तवः इव गमिष्यन्ति वा अथवा केवलं स्वस्य स्वेच्छया गमिष्यन्ति वा अथवा गच्छन्ति अनुसरन्ति वा? नेक्स्ट्। तथापि एकः गायकः तं श्रोतुं गच्छन्ति वा अथवा अनेकाः जनाः इति लक्षशः जनाः आगतवन्तः मिक् जागर् श्रोतुं तथापि। नेक्स्ट्। तथापि बान् जोवि श्रोतुमपि तथा जनान् अपि तादृशजनाः सन्ति। नेक्स्ट्। नेक्स्ट्। तं श्रोतुं गच्छन्ति वा तत्र वाद्यं निपुणः वा अथवा किमपि स्तरः अग्रे वा अतः मम मित्रं गतवान् अतः अहमपि गच्छामि अग्रे। नेक्स्ट्। That's the video. अस्तु, ज़ूरिक् मध्ये 50,000 जनाः एकस्थले आगतवन्तः। अहं म्यूट् कृतवती यत् तत् श्रोतुं मा आवश्यकं, केवलम् अहं ज्ञातुम् इच्छामि तादृशजनानपि तं निपुणः ज्ञातुं तत्र वाद्ये अपि तावदृश्य तत्र तस्मिन् प्रदेशे 50,000 जनाः तान् द्रष्टुमेव अपि आगतवन्तः। किमर्थम् इति मम प्रश्नः, यतः तावत् स्तरः नास्ति तेषां वाद्यम् इति मम मतिः। अस्तु, किञ्चित् पश्यामः कीदृशस्तरः अस्ति, किं कुर्वन्ति तद्दृष्ट्वा ते सर्वे अपि गृहं गत्वा अपि वाद्यम् अभ्यासं करणीयम् इति चिन्तयन्ति वा अथवा तेषां वस्त्राणि अपि अहं धरामि चेत् मम स्तरः सङ्गे अपि। ओके, यू कैन स्टॉप द वीडियो नाउ प्लीज। You can stop it here. Yep. So, मनुष्यस्य अभिवृद्धिं करोति चेत् साधु अथवा न इति गतानुगत्वं किमपि लक्ष्यं भवेत्, प्रयोजनं भवेत्। अथवा बान् जोवि इति गणे इति विश्वे कोटिशः जनानाम् उन्मत्तः गतानुगतिकत्वं केवलं तेषु न, रोलिंग् स्टोन्स्, ग्रेट्फुल् डेड्, जस्टिन् बीबर् इत्यादि सङ्गीतकलाकारेषु पश्चिमं सङ्गीतं मध्ये 1960s काले तथा प्रथमचित्रम् आसीत्, बीटल्स् इति नाम्ना गानगणः आसीत्। ते उन्मत्तान् जनान् आकर्षितवन्तः, नूतना शैली सङ्गीतं निर्माणं कृत्वा प्रदर्शितवन्तः। तस्मिन् समये अपि US मध्ये वियट्नां युद्धं तस्य युवानां विरोधं च आसीत्। अतः युवानां नूतनं सङ्गीतं गानं च शैल्याम् उन्मत्तं प्रकटितवन्तः, यतः तस्मात् तेषां व्यक्तित्वम् अपि सूचयति। तस्मिन् उन्मत्तभावाः मतिभ्रमवृत्ताः औषधाः स्वीकृतवन्तः युवाः उच्चैः उत्क्रोशः कुर्वन्तः आसन्, गतानुगतिकत्वम् इति भासते। अतः कुतः इति मम प्रश्नः। कस्यापि गणस्य भागीयः भवेत् इति सहजतया मानवानां लक्षणं। बीटल्स् सङ्गीत अध्यायस्य विषयस्य गतानुगतिकत्वम् एव सङ्गीतशास्त्रज्ञाः रसिकाः अपि न। कथं जानीमः? कदाचित् तेषां वाद्यं श्रवणेन विना कोलाहलं कृतवन्तः आसन्। तद् गमनापूर्वमेव तत्र घोषणं कृत्वा किमपि गायकः आगत्य किमपि श्रोतुम् अशक्यम् इति उक्तवन्तः। गायकः अपि दुःखितः यत् अस्माकं वाद्यमपि श्रुत्वा अपि केवलम् उच्चैः कोलाहलं कुर्वन्ति, किमर्थम् इति ते अपि न इच्छन्ति। मानवाः सङ्घजीवः, अतः अन्यैः सह कस्मिन्नपि गणे अभविष्यत् इति लक्ष्यं तेषां। मुख्यः विषयः एषः, तेषां मतम् अस्ति वा इति मम अभिप्रायः। यतः अन्यं किमपि योजना नास्ति चेत्, लक्ष्यं किमपि नास्ति चेत्, अतः मम मित्रं किमपि करोति अहमपि करोमि इति मनसि चिन्तनम् उद्भवति। अतः मतं किमिति
परिशीलनीयं। भगवद्गीतायां तृतीय अध्याये 31तमे श्लोकः, ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो अनुसूयन्तो मुच्यन्ते तेऽपि कर्मभिः। अग्रिमे श्लोके अपि एतत् पदम् अस्ति, ये त्वेतत् अभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढास्तान् विद्धि नष्टानुचेतसः। अस्मिन् सन्दर्भे मतम् इति पदस्य अर्थः शिक्षणम्, अन्यः अर्थः गीतायाम् अपि अस्ति। 7मे अध्याये 18तमे श्लोके उदाराः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थित सहि युक्तात्मन् मामेवानुत्तमां गतिम्। अस्मिन् श्लोके मतम् इति पदस्य अर्थः अभिप्रायः। 18 अध्याये 6तमे श्लोके एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानिति मे पार्थ निश्चितं मतम् उत्तमम्। एतस्मिन् श्लोके मतम् इति पदस्य अर्थः कस्मिन्नपि विषये अथवा कस्मिन्नपि जने विश्वासम् इति। एषः अर्थः अहं स्वीकरोमि अन्तिमे। तस्मिन्नपि विषये अपि मम विश्वासमस्ति चेत् तथा कमपि अहम् अनुसरामि चेत् तथा मम मतं तथा भवेत्। एषः अर्थः अहं स्वीकरोमि। अहं चिन्तयामि यत् स्वस्य मतं नास्ति चेत् गतानुगतिकत्वं भवति। किमपि अनुसरणीयम् अथवा कमपि अनुसरणीयं जनैः सह भवेत् इति भावः दृढमस्ति। किमपि अनुसरामः चेत् सन्तुष्टः भवामः, यतः वयं सङ्घजीवाः। जनानां मतं नास्ति चेत् नष्टः इति भावः अनुभवन्ति, अतः किमपि अनुसरन्ति, यतः कस्यापि गणस्य भागीयाः भवेयुः। गणस्य भागीयः अस्ति चेत् सुखम् अनुभवन्ति, तथा गतानुगतिकत्वम् उत्पन्नः। रोलिङ्ग् स्टोन्स् अथवा बीटल्स् अनुसृताः अधिकाः उन्मत्ताः इति मन्ये। तान् अनुसृताः सामान्यतः मन परिवर्तयन्तः नवनौषधाः स्वीकुर्वन्तः सन्तः। प्रायः सङ्गीतवाद्यं सम्यक् अथवा श्रेष्ठं वा न वा इति प्रश्नः न, केवलं तान् अनुसृतानां जनानां भागीयः भवेत्। उन्मदाः यावत् अस्ति इति अहं वदामि। केवलं तेषां सङ्गीतवाद्यकलायाम् उत्सुकः न, तेषां वस्त्रेषु, तेषां पुत्रेषु, तेषां परिवारेषु, प्रतिवाक्येषु इत्यादि। बान् जोवी इति सङ्गीतं गणः अस्ति, तान् द्रष्टुं जनाः प्रयाणं कुर्वन्तः सन्ति। यत् एका महिला जपान्तः प्रयाणं कृतवती, मध्ये जपान्तः आगत्य तान् दृष्ट्वा गतवती। केवलं तान् द्रष्टुं जपान्तः आगतवती, तावदेव उन्मत्तः गणः। जपान् द्रष्टुं तस्मिन् दिने एव प्रतिगतवती। प्रदर्शनानन्तरं जपान् देशं प्रतिगत्य तत्र किमपि न, केवलं तत् सायङ्काले एव आसीत्। बान् जोवी द्रष्टुं गमनं दूरतः सामान्यविषयः इति मया ज्ञातं। यत् अनेकाः जनाः एवं कुर्वन्तः सन्ति। तत्र देशे अपि US मध्ये अपि एकस्मिन् पश्चिमतटतः बास्टन् तः क्यालिफोर्निया गमनम् एकदिनपर्यन्तमेव तद् दृष्ट्वा प्रतिगमनं किमपि मूल्यमपि कुतः न जानामि। अनेकाः जनाः एवं कुर्वन्तः सन्ति। अन्यं किमपि मतं नास्ति चेत् ईदृशं गतानुगतिकत्वं भवति इति अहं चिन्तयामि। एका महिला वदति, बाल्यकाले अहं बान् जोवी द्रष्टुं गतवती, तदा इदानीं मम पुत्र्या सह तामपि आनयामि, इदानीं पौत्रानपि आनयामि, अतः किमपि मतं शरणागतः इति भासते। तेषु जीवनेषु उत्तेजयितुम् अन्यं किमपि नास्ति, केवलं तेषां धनार्जितं वृत्तिः, अनन्तरं गृहे परिवारम्, अनन्तरं शून्यः। अतः उत्तेजनं कुतः? तावत् धनं समयः न व्ययम् अस्ति चेत् सन्तुष्टः भवन्ति।
परन्तु कति जनाः तान् द्रष्टुम् आगतवन्तः? आट्वानगरे 14,000 जनाः, टोराण्टो नगरे 20,000 जनाः, इटली मध्ये पूर्वं चित्रम् आसीत् 50,000 जनाः, अधिकाः जनाः इत्यादि। एकवारं क्वेबेक् मध्ये पूर्वतनचित्रे आसीत् 1,00,000 जनाः आगतवन्तः, वाद्यं प्रदर्शनं द्रष्टुम् उपस्थिताः। वयं सरलसंस्कृतं पाठयामः चेत् कति जनाः आगमिष्यन्ति इति चिन्तयामि। किमर्थमिति मुख्यः प्रश्नः। निश्चयेन तान् जनान् आन्दोलनीयं, तावत् संख्या प्राप्तुं शक्नुमः किम्? गतानुगतिकत्वं संख्या मुख्या। एतत् चित्रं टिम् होर्टन्स् पुरतः प्रतिदिनं प्रातःकाले तत्र दीर्घा पङ्क्तिः, तावत् दीर्घ इत्युक्ते वयं न चिन्तयामः। तत्र काफ़ी पानं लभ्यते, केवलं प्रतिदिने प्रातःकाले दीर्घा पङ्क्तिः, यावत् दीर्घमहं तत्र गन्तुमपि मध्ये मध्ये गन्तुमपि किञ्चित् बहु क्लिष्टम् आसीत्। यदा मन्दिरे देवस्य पुरतः अर्चनार्थम् अथवा दर्शनार्थं कथं तिष्ठन्ति पङ्क्त्यां, तथा एव दीर्घपङ्क्त्यां, परन्तु काफ़ी देवता परन्तु तत्र काफ़ी पानं तावती रुचि अस्ति वा न वा इति मम प्रश्नः। केवलं पुरतः कोऽपि काफ़ी पानं स्वीकृतवती, तत् तावत् दीर्घं तस्मिन् गणे अस्ति चेत् एव स्तरः मम तावत् स्तरः अस्ति उन्नतः। अस्तु, परन्तु काफ़ी पानं तावती रुचि अस्ति इति अहं न विश्वसामि। गृहे कर्तुं न शक्यते किं? गृहे कृत्वा थर्मस् मध्ये स्थापयित्वा आनेतुं किमर्थम् अशक्यं? हस्ते टिम् होर्टन्स् चषकः अस्ति चेत् तस्य स्तरः उपरि भवति इति चिन्तयन्ति। सर्वैः सह भवामि गतानुगतिकत्वम् इति। ओके, नेक्स्ट् स्लैड्। तथा एव स्टार्बक्स् विषयस्य अपि एवमेव। स्टार्बक्स् काफ़ी पानम् उपरि स्तरे अस्ति इति मूल्यमपि अधिकम् अस्ति, तथा एव द्विगुणीकृतं, तथा एव तस्मात् कारणात् तेषां काफ़ी पानस्य मूल्यम् अधिकं। परन्तु तेषु आपणेषु वैफै अपि लभ्यते। तत्र उपविश्य सङ्गणके किमपि उट्टङ्कनं तस्मिन् चित्रेण, नेक्स्ट् स्लैड् प्लीस्, करोति चेत् बहु कूल् अपि। नेक्स्ट् स्लैड्। तत्र आसन्दाः सन्ति, तत्र उपविश्य उट्टङ्कनं करोति चेत् बहु कूल् इति भासते। अतः गतानुगतिकत्वं भवति। सर्वे अधिकं मूल्यं काफ़ी पानं पातुं तत्र गच्छति। अहम् अधिकं मूल्यं काफ़ी पानं स्वीकरोमि। चषकः मुख्यः अत्र। नेक्स्ट् स्लैड् प्लीस्। एवं मुम्बै मध्ये स्टार्बक्स् अस्ति। यदा भारतीय काफ़ी पानं न्यूनं किल, तदापि योगस्य स्थितिः अहं, नेक्स्ट् स्लैड्। तथापि योगस्य स्थितिः, अहं योगकक्षा गच्छामि इति वक्तुमेव जनाः योगशिक्षणं कक्षा गच्छन्तः सन्ति। कक्षायां वस्त्राणि मुख्यः विषयः। नूतनानि लूलुलेमन् इति नाम्नः वस्त्राणि धरति चेत् उपरि स्तरे अस्ति योगासनानि। तेषाम् अभिप्रायः एषः, योगासनस्य विषयः चिन्तनं नास्ति, केवलं वस्त्रेषु। अस्तु, गतानुगतिकत्वं साधु अपि भवति। नेक्स्ट् स्लैड्। लूलुलेमन् अस्ति, केवलं सर्वे योगकक्षायामपि उपविश्य तत्र लूलुलेमन् इति ट्याग् भवति चेत् एव श्रेष्ठतर योगा अस्ति। गतानुगतिकत्वं साधु वा अपि कस्मिन् सन्दर्भे अपि अस्ति। पूर्वतने उदाहरणे कोऽपि बाञ्जोवि प्रदर्शनं दृष्ट्वा तस्य वाद्य अभ्यासः प्रेरणं करोति चेत् साधु विषयः एव। तत् वारं वारं दृष्ट्वा तस्य वाद्यशिक्षणं, पठनम्, अभ्यासं च अग्रे गच्छति चेत् अपि सम्यक् भवति। तस्मिन् किमपि परिवर्तनेन विना केवलं गतानुगतिकत्वं चेत् एषः दोषः इति चिन्तयामि, अथवा अन्धः अन्धान् नयति एव।
वस्त्राणां विषयस्य एवमस्ति संज्ञे स्तरः वस्त्राणि अनुसृत्य भवति अस्मासु मनस्सु स्तरचिन्तनम् अस्ति चेत् वस्त्रस्य विषयस्य जागरूकः भवेत् नो चेत् चिन्ता नास्ति जागरूकः कथम् अन्ये कीदृशानि वस्त्राणि धरन्ति अत्र गतानुगतिकत्वम् आरभते गणेन सह भवेत् इति चिन्तनं सर्वदा असाधु न हरे कृष्ण जनाः अधिकाः मिलित्वा गायन्तः सन्ति तस्मिन् सन्दर्भे वयमपि उपविशामः चेत् भक्तिभावः उद्भवति अपि च स्वस्य चिन्तनम् उपरि भवति मम रुचिः अस्ति वा न वा इति प्रश्नः तस्मिन् कोऽपि करोति अतः अहं करोमि न कदाचित् संस्कृतस्य विषयस्य अपि जनेभ्यः न रोचते संस्कृतं छात्राणां संख्या अधिका अस्ति चेत् तस्मिन्नपि गतानुगतिकत्वं भवति परन्तु पूर्वतन कथायाम् अहम् उक्तवती यत् गतः एकः एव अनुगताः अधिकाः भवेयुः भवति अनन्तरं रुचिः उद्भवति अहम् इति अहं चिन्तयामि रुचिः उद्भवति चेत् अग्रे गच्छति प्रोत्साहनेन विना नो चेत् अस्माकं कार्यं क्लिष्टं भवति किञ्चित् गतानुगतिकत्वं भवेत् चिन्तनमपि भवेत् तथा जनाः अग्रे गच्छन्ति सो नेक्स्ट I will use the video गतानुगतिकत्वम् इति सम्यक् अपि भवेत् इति एषः मुद्रणं no the last video अस्तु एकं गीतम् अस्ति प्रसिद्धः गीतम् इति नूतन तत् मुख्यं न मुख्यविषयः डेलाइट प्रोजेक्ट इति नाम्नः इति क्राउड इत्युक्ते गतानुगतिकत्वम् इति फैनान्सिंग् अपि तत्र मूल्यं दातव्यं कस्मिन्नपि वेब्सैट् मध्ये स्थापनीयम् इति गणाः रुचिः गणेषु इति रुचिः प्राप्तव्यं चेत् ते धनं ददाति तस्मिन् प्रोजेक्ट् मध्ये दि डेलाइट प्रोजेक्ट् अस्ति एक उदाहरणार्थम् अहं स्वीकरोमि यत् गीतमस्ति प्रसिद्धगीतम् अहं सम्यक् न जानामि परन्तु विश्वे एकैकः एकं स्वस्य अनुभव अनुसारेण तत् गीतवन्तः तत् वाद्यं कुर्वन्ति अथवा किमपि प्रदर्शनं कुर्वन्ति तेषां रीत्या सो विश्वे एकैकः तस्य केवलं तावत् इच्छन्ति यावत् इच्छन्ति तावदेव प्रदर्शितवन्तः मुद्रणं कृतवन्तः प्रेषितवन्तः तत्र डेलाइट प्रोजेक्ट् सः एव गायकः सर्वे अपि स्वीकृतवान् अपि विश्वे अपि एकैकस्य अपि तावत् रीत्या अपि गीतं गीतवन्तः इति प्रदर्शितवन्तः इति विश्वे एकं प्रोजेक्ट् अतः सर्वे भागीयः भवेयुः साधु विषयस्य भागीयः भवेयुः अग्रे गच्छन्ति यत् अभ्यासं कुर्वन्ति कस्मिन्नपि साधु विषयस्य भागं स्वीकृतवन्तः इति किञ्चित् उत्तेजनं कृतवन्तः सादृशविषयस्यापि वयमपि कर्तुं शक्यते यत् किमपि उत्तमं प्रोजेक्ट् अस्ति तस्मिन्नपि एकैकः इदानीं वेदान्त सोसैटी आफ् टोराण्टो मध्ये बालानां शिक्षणे अहं विवेकानन्दस्य 150 जन्मदिनस्य सन्दर्भे एकैकः बालाः एकं विवेकानन्दस्य वाक्यं किमपि अधिकृत्य तत् कुर्वन्तः तत्र कृतवन्तः तत्र एकैकः अथवा आङ्ग्लभाषायां वा कण्ठस्थीकृत्वा उक्तवन्तः अथवा संस्कृतेन अनुवादं प्रयत्नं कृतवान् तत्र एव अपि कृतवन्तः तत्र मुद्रणं कुर्मः अन्तिमे जून् मासे प्रदर्शयिष्यामः तत्र प्रदर्शने तथापि कुर्यात् यू कैन स्टॉप द वीडियो नाउ तपि साधु अपि उपयोगाः अपि सन्ति ते केऽपि भागीयः भवेयुः अहम् उत्तीर्णा भविष्यामि अथवा साधु प्रोजेक्ट् मध्ये अहं भागं स्वीकृतवती अतः अहम् अग्रे गच्छामि उत्तेजनं प्राप्नोमि तथापि अस्तु तदा समापयामः धन्यवादः
काः प्रश्नाः अथवा टिप्पण्यः? गतानुगतिकत्वं वा लोकोभिन्नरुचिः वा? न गतानुगतिकत्वम् आरम्भे अनन्तरं लोकरुचिः भवेत्, परन्तु ये आवश्यकं नास्ति यत् तथा कीदृश इति कार्यमस्ति, केवलं जनाः कुर्वन्ति चेत् भिन्नरुचिः लोको भिन्नदृष्टिः इत्यपि एकम् एव सम्भवं दृष्ट्वा भिन्नदृष्टिः इति व्यूस् जानामि, परन्तु ते अहम् अङ्गीकरोमि, परन्तु तेषु अपि रुचिः कस्य विषयस्यापि समानः भवेत्, यतः विषयमपि एकः, मम दृष्टिः भिन्नः भवेत्, परन्तु तावत् भेदः नास्ति, यतः अहं सङ्गीतं स्वीकृतवती, एकं भिन्नवाद्यं कृत्वा अपि प्रदर्शनं कृतवन्तः, एकैकं भिन्नरीत्या गीतवन्तः अथवा भिन्नरीत्या प्रदर्शितवन्तः, परन्तु विषयस्य एकं गीतं वा विषयस्यापि एकं लक्ष्यमेव अस्ति, अतः भेदः केवलं प्रदर्शनं मध्ये, अपि च तस्मिन्नपि किमपि सीमा अस्ति, कापि सीमा अस्ति यत् तस्मिन् मम तादृशभेदः न भवेत्, यतः उदाहरणार्थम् अहं योगासने अपि वस्त्रविशेषं वदामि, तावत् भेदं न भवेत्, किञ्चित् भेदम् अस्ति तस्मिन्नपि, अहं तस्मिन् गणे एव अस्मि, तथा एव तद्भेदः अस्ति, न्यूनः सीमा अपि अनन्तरं न गच्छामि। Can you put your mic back on? I'm sorry. Can you put your mic back on? Thanks. शीर्षके मतम् उत गतानुगतिकत्वम् इत्यत्र मतम् इति कस्मिन् अर्थे तत्र प्रयुक्तः शब्दः? अन्तिमे गीताश्लोकम् अहं तत् स्वीकृतवती यत् विश्वासं कस्मिन्नपि विषये अथवा कस्मिन्नपि जने विश्वासं। तर्हि यत्किमपि भवतु, यः कोऽपि कार्यक्रमः भवतु, अन्यैः सह एकः नूतनतया गच्छति तर्हि तद् गतानुगतिकत्वं किम्? आरभते यत् तत् जनसङ्ख्या मम चित्राणि उदाहरणानि सन्ति यत् चित्रेषु गणसङ्ख्या अपि तावत् अधिकम् अस्ति चेत् तत्र गतानुगतिकत्वं भवेत्। अहम् एकेन सह अपि कुत्रापि गच्छामि, तत् तावत् पर्यन्तम् अस्ति चेत् तत्र किञ्चित् फ्लो नास्ति, तत्र गणः नास्ति। इत्युक्ते जनद्वयमपि गणः एव नो, अस्मिन् सन्दर्भे न, अस्मिन् सन्दर्भे संख्या भवेत्, अतः लक्षशः जनान् अपि मम लक्ष्यं किमस्ति तत् दृष्ट्वा वयं चिन्तयामः कथम् अस्माकं किमपि वयं कर्तुम् इच्छामः, संस्कृतशिक्षणं वा किमपि, कथं लक्षशः जनान् किमर्थम् आन्दोलनं न करणीयम् इत्यादि अस्माभिः इदानीं न, परन्तु अग्रे कथम् इति तद् दृष्ट्वा वयं परिशीलयामः। केवलं ते वाद्यं न शृण्वन्ति, केवलं वस्त्रेषु ते न उत्सुकाः सन्ति, केवलं ते 10 जनाः कुर्वन्ति, अहं भागीयः भवेत्, अतः अहमपि तत्र गत्वा अहं भागं स्वीकरोमि, तथा एव इति संख्या इति 100 जनाः अस्मिन् प्रकोष्ठे सन्ति चेत् सर्वे अपि उपरि दृष्ट्वा अहमपि किं कुर्वन्ति इति वदन्ति, ते अपि न, ते जनसंख्या अस्ति चेत् तथा एव पर्याप्तं भवति। तर्हि संस्कृत आन्दोलने इतोपि जनसंख्या कापि वर्धेत तर्हि अनन्तरं तु निरन्तरं तथा एव अतः एव तत्र कोलेवेरी न ह्रासः न भवेत्, किमपि वयं कुर्मः तत् आन्दोलनीयं, तत् उत्सुक जनाः
भवती वदतु कृपया। परं मतमिति शब्दस्य भवती अभिप्रायं विश्वासमिति दत्तं। भवत्याः रुचिरनुसारेण तद् शब्दस्य अर्थो दत्तः। वै तदेव भवान् कथितम् लोकानां भिन्नरुचिः इति। रुचि अनुसारेण रुचिरनुसारेण भवितुमर्हति। अहमपि अन्यत् गतानुगतिकं तत्रापि प्रवेष्टुं शक्यते, परन्तु अहम् अङ्गीकरोमि यत् रुचिः अस्ति चेदपि जनाः गमिष्यन्ति, परन्तु अहं चिन्तयामि तत् एकैकस्मिन् उदाहरणे तत्र रुचिः न मुख्यः, केवलं ते चिन्तयन्ति जनसङ्ख्या तस्मिन् गणे एव भवेयुः इति चिन्तनम् अस्ति इति मम अभिप्रायः अस्ति। यत् एकैकः तस्मिन् विषये अपि रुचिः न मुख्यः, भवेत् वा न भवेत् इति अनन्तरं चिन्तयन्ति। आरम्भात् ते चिन्तयन्ति तावत् जनसङ्ख्या कुर्वन् अस्ति चेत् अहमपि तस्मिन् भवेत् इति प्रथमचिन्तनम्। अनन्तरं कस्मात् कारणात् रुचिः उद्भवति इति किञ्चित् भेदः भवती चिन्तयितुं शक्यते। कस्मात् कारणात् अयं पुरुषः अस्यां रीत्यां चिन्तयति इति कोऽपि न जानाति। अनन्तरं ज्ञास्यति इति मम अभिप्रायः। प्रथमतया ते तस्मिन् विषये एव भागं स्वीकुर्वन्ति, अनन्तरं रुचिः अस्ति वा इति चिन्तयन्ति। काफीपानस्य विषयः चिन्तयतु। अहं टिम् होर्टन्स् चषके मम गृहात् एव काफीपानं स्थापयित्वा ददामि चेत् तावत् सुन्दरं सम्यक् काफीपानम् अस्ति इति अहं चिन्तयामि। यत् रुचिः न केवलं सर्वे कुर्वन्ति, यत् भाग्यः मुख्यः, परन्तु अनन्तरं रुचिः अस्ति वा न वा कति जनाः चिन्तयन्ति इति मम प्रश्नः। मम सम्पूर्ण उत्तरं नास्ति मम समीपे। अहं केवलं चिन्तयामि यत् वयं मम लक्ष्यं किमस्ति, अधिकजनान् आन्दोलनं कथं करणीयम् इति। अतः तावत् तान् दृष्ट्वा अपि संख्यावर्धनं करिष्यामः चेत् तथा एव रुचिः उत्पन्नः इति प्रायशः अहं चिन्तयामि। केवलं सूचयामि। साधु वा? तिरुपतौ जनसम्मर्दः, भक्तानां सम्मर्दः तावान् वर्तते। आम् हरिकृष्ण अपि तथा एव अहम् उदाहरणं तदपि तर्हि गतानुगतिकत्वं भवति। तथा एव अहं हरिकृष्ण उदाहरणमपि अहं दत्तवती यत् अस्मिन् देशे हरिकृष्णजनाः अपि अधिकाः सन्ति। तथा एव अहं तस्मिन्नेव एकं रुचिः अस्ति, विश्वासमस्ति। प्रथमकथायां वयं जानीमः यत् भिक्षुकः गतः, परन्तु अनन्तरं सर्वे जनाः किमर्थं तत् अनुसरन्ति? विश्वासमस्ति, साम्प्रदाये विश्वासमस्ति। तत् कृत्वा मम किमपि लाभः अस्ति इति चिन्तयित्वा विश्वासमस्ति प्रथमतया। तत् साम्प्रदायः किञ्चित् भिन्नः विषयः। अहम् उदाहरणम् उक्तवती यत् हरिकृष्णमन्दिरे अपि तस्मिन् विषयस्य उत्सुका विना एव तत्र उपविश्य चेत् तत्र भक्तिभावम् उद्भवति अथवा रुचिः न, परन्तु जनैः सह भवामि इति भावमपि अस्ति। सो भिन्नविषयः, परन्तु किञ्चित् योग्यमस्ति, तत् प्रष्टव्यम्। गन्तृषु मम मतानुसारं त्रिविधाः सन्ति। केचन विश्वासेनैव गच्छन्ति, प्रथम। द्वितीयविध कुतूहलेन गच्छन्ति, जिज्ञासया गच्छन्ति। तृतीयविधाः गतानुगतिकाः भवितुमर्हति। तेषां प्रतिशतं कियत् तद् भिन्नभिन्नस्थाने भिन्नभिन्नं भवितुमर्हति। इदानीं तृतीयप्रकारे गतानुगतिकेषु अपि
पुनः तत्र केचन आरम्भे गतानुगतिकत्वेन गतवन्तः, पश्चात् तत्र तेषां सत्त्वकारणेन ते तत्र सत्यम् अवगत्य विश्वासं कुर्युः अथवा प्रतिगच्छेयुः, परित्यजेयुः। तादृशाः अपि किञ्चित् जनाः आन्तं गतानुगतिकाः भवितुमर्हन्ति। साधु साधु तर्हि वयमुक्ता क्षम्यतां, तत्रैव पुनः योजयामि। सामान्यतः धार्मिकविधिषु पूजा इत्यादि इत्यादि तदस्ति किल, तत् सामान्यजनान् उद्दिश्य निर्मितानि पूजाविधानानि सर्वाणि अपि सामान्यलोकान्, यतः प्रबुद्धाः निराकारभगवन्तम् अवगन्तुं विश्वसितुं पूजितुं शक्नुयुः, परन्तु सामान्याः लोकाः निराकाररूपम् अवगन्तुं मार्गं च प्राप्नुवन्ति। क्षम्यताम्। साम्प्रतं दशकलानां विश्रामविरामः शौचालये दशकलासु वयम् उत्यागमिष्यामः।